हरि ओम सर्वेषां स्वागतम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतम्। वयं श्री अरविन्दस्य दि मदर् इति आङ्ग्लपुस्तकस्य संस्कृतपार्श्वं पश्यन्तः स्मः। एतत् श्री अरविन्दाश्रमः पुदुच्चेरी संस्कृतकार्यालयतः मुद्रितमस्ति पुस्तकं। तत् पुस्तकम् आधारं स्वीकृत्य वयं श्रीमातुः विषये श्री अरविन्दः किम् उक्तवान् इति वयं पठन्तः जानन्तः गच्छामः। अद्य षष्ठमः भागः। तत्र षष्ठे भागे विषयः कः इत्युक्ते दिव्यमातुः श्रीमातुः शक्तयः इति। श्रीमातुः चतस्रः शक्तयः तस्याः चतस्रः प्रमुखाः व्यक्तित्वमूर्तयः तदीय दिव्यतायाः अंशाः विग्रहाः च यत् द्वारा इत्युक्ते यस्मात् सा स्वसृष्ट जीवेषु कार्यं करोति लोकान्तरेषु स्वीयसृष्ट वस्तुषु सुव्यवस्थां सामञ्जस्यं च स्थापयति निज शक्ति सहस्राणां च तत्तत् कार्यनिर्देशं करोति। यस्मात् सा करोति तत् सर्वमपि सा कथं करोति इति अत्र अस्माकं सविवरं सूचयन् अस्ति। माता एका एव, किन्तु सा अस्माकं सम्मुखे नानारूपैः आविर्भवति। अनेकाः तस्याः शक्तयः व्यक्तित्वमूर्तयः च बहवः तस्याः अंशसम्भूतयः विभूतयश्च याः विश्वे तदीयकार्यं कुर्वन्ति। एतत् अस्माभिः ज्ञातव्यम्। तत्र तस्मात् तस्याः आगताः, तस्याः शक्तिः अस्ति, ततः अंशसम्भूतायाः तस्याः अंशात् एव तत्र सम्भूतायाः विभूतयः च तत्र तस्याः शक्तयः च सर्वमपि तत्र विश्वे स्वकार्यं कुर्वन्त्यः सन्ति। याम् अद्वितीयां वयं माता इति आराधयामः सा खलु सकल जगदधिष्ठात्री भगवतः चिच्शक्तिः। या अद्वितीया या माता या शक्तिः इति वयं चिन्तयामः, वयम् आराधयामः, तत् किम् इत्युक्ते सकल जगदधिष्ठात्री सा भगवतः चिच्शक्तिः, पुरुषोत्तमस्य चित् शक्तिः, तत्र अन्तर्लीनः शक्तिः अपि सा एव। एका अपि सा तथा अनेकरूपा यथा तस्याः गतेः अनुसरणं क्षिप्रतममनसः मुक्ततमविशालतमबुद्धेः कृतेऽपि असम्भवम्। तस्याः स्वरूपं ज्ञातुं वा तस्यां यदि ताम् अनुसर्तुं प्रयत्नं कर्तुं वा यद्यपि मनसः बहु वेगवत् इति यद्यपि वदामः, इत्युक्ते यक्षधर्मराजयोः सम्भाषणे अत्यन्तवेगवत् किम् इत्युक्ते मनः इति उक्तवान् इत्यपि वयं यक्षप्रश्नेषु कदाचित् उक्तवन्तः, बालान् अपि वयं वदामः। परन्तु मातुः शक्तिम् अनुसर्तुम् अस्माकं तत्र मनांसि अथवा एतत् मनः इत्येतत् वदामः, तत् असम्भवमेव। तत् अपि
ముక్తతమ విశాలతమ బుద్ధేః కృతే అపి అసంభవం. తావత్ వేగవంతం తాం గ్రహీతుం న శక్యతే. శ్రీమాతా పరమేశ్వరస్య చేతనాశక్తిః చ స్వీయ సకల సృష్టేః అత్యంతం ఊర్ధ్వస్థా సా. తస్యాః శక్తేః ఊర్ధ్వమపి అస్తి सा एव, किन्तु तस्याः गतिविधीनां कश्चित् अंशः तदीय विग्रहेषु द्रष्टुम् अनुभवितुं च शक्यते. तर्हि वयं यदि मनः न शक्नोति इत्युक्ते कथं तत् ज्ञातुं शक्नुमः इत्यत्र अत्र भगवान् श्री अरविन्दः वदति, गतिविधीनां कश्चित् अंशः कुत्र दृश्यते? तदीय विग्रहेषु. तदीय आकारः वयं गुणम् इति यदि साकारम् इति यदि वयं यदि पश्यामः, तद्वारा किञ्चित् अनुभूतिमपि वयं कर्तुं शक्नुमः. कृपावशात् स्वसृष्टजीवानां समक्षं यानि दिव्यरूपाणि धृत्वा सा आविर्भूता तेषु अपि तदीयांशः द्रष्टुम् अनुभवितुं च शक्यते. एतदपि तस्याः कृपा एव. एते आकाराः विग्रहाः इति यद् वयं पूर्वमुक्तवन्तः, रूपाणि च अधिकं बुद्धिग्राह्याणि यतोहि येषां स्वभावः कर्म च अधिकं निर्दिष्टं सीमितं च भवति. यतः एतत् लिमिटेड् पवर् इत्युक्ते तत्र सीमितं भवति इति तस्याः तत्र शक्तिः वा तस्याः स्वभावः वा तत्र सीमितं भवति इति कृत्वा तत् वयं ज्ञातुं शक्नुमः. श्रीमातुः सत्ता त्रिविधा. इदं ज्ञानं युष्माकं तदा भविष्यति यदा. त्रिविध इति एतत् ज्ञानं कदा भवति इत्युक्ते यदा भवन्तः तया चिन्मयशक्त्या सह एकात्मतायाः स्पर्शम् अनुभविष्यन्ति. अन्तः पश्यन्तु, तत्र अन्तः तस्याः तत्र चिन्मय, तत्र इत्युक्ते तस्याः मनसि यद् अस्ति तां शक्तिं यदि वयम् एकात्मतया स्पर्शम् अस्माकम् आत्मद्वारा तस्याः यदि दिव्यात्मानं यदि वयं स्पर्शं कर्तुं शक्नुमः तर्हि तस्य अनुभवः अस्माकं भविष्यति. तत् अनुभविष्यन्ति या अस्मान् अखिल ब्रह्माण्डं च धारयति. तदा सर्वं ब्रह्माण्डं सा यद्यपि धरति इति कारणात् वयं तत् अनुभवमपि प्राप्तुं शक्नुमः. तत्र विश्वातीता सा आद्या पराशक्तिः लोकानाम् उपरि तिष्ठन्ती इमां सृष्टिं परमेश्वरस्य सदा अव्यक्तरहस्येन सह संयोजयति. एषा यत् विश्वातीता एका शक्तिः अस्ति इति वयम् उक्तवन्तः खलु, तत्र स्थित्वा सा सृष्टिं करोति इति. तत्र परमेश्वरस्य अव्यक्तरहस्येन सह तस्याः शक्तिः मिलित्वा भवति इति. सा विश्वव्यापिनी विश्वरूपा महाशक्तिः इमानि सर्वभूतानि सृजति. इमाः सकलाः असंख्याः शक्तिः प्रक्रियाः च धारयति, अनुप्रविशति, पोषयति, परिचालयति च. तस्याः
द्वारा यदागतं सा शक्तिः कथं कार्यं करोति इति अत्र सूचयति। व्यष्टिरूपिणी जीवभूता सा स्वसत्तायाः अनयोः द्वयोः विशालतररूपयोः शक्तिं मूर्तिमतीं करोति। तदेव सा तथा अस्ति। तत्र विश्वातीतशक्तिम् अपि च विश्वात्मा शक्तिम् अपि द्वयमपि सा परिशीलयति। तत्र विशालतररूप द्वयोः अपि विशालतररूपौ एतौ द्वावपि అయితే తర్హి శక్తిం మూర్తిమతీం కరోతి తదా ఏకా శక్తి తత్ర సాకారా శక్తి భవతి సా ఇదం రూపద్వయం సజీవం అస్మాకం సమీపస్థం కరోతి ఏతరూపద్వయమపి అస్మాకం సమీపం కరోతి సా మానవ వ్యక్తిత్వస్య దివ్య ప్రకృతేః చ మధ్యస్థతాం విదధాతి एतत् अस्माकम् आवश्यकं सा दिव्यप्रकृतेः अपि च मानवव्यक्तित्वस्य च मध्यस्था तु अवश्यं भविष्यति तदा अस्मान् सा रक्षति इति तस्याः स्वरूपम् अस्माभिः ज्ञातव्यम्। अग्रे इतोपि तस्याः दिव्यमातुः विषये एव कथनं भवति। अग्रे इतोपि स्पष्टं ज्ञातुं प्रयत्नं कुर्मः। जयतु जयतु संस्कृतं, जयतु जयतु भारतम्। अवगच्छामः, अनुसरामः।